આપ સૌને મારા જય શ્રી કૃષ્ણ યુટ્યુબ ચેનલ વ્રત કથાઓમાં આપનું સ્વાગત છે આજે આપણે આ વિડીયોમાં સાંભળવાના છીએ વિષ્ણુ ભગવાનના એકસો આઠ નામ એટલે કે વિષ્ણુ અષ્ટોતર સતનામાવલી શુભ એકાદશીના દિવસે સાંભળવા માત્રથી મોક્ષની પ્રાપ્તિ થાય છે તો ચાલો સાંભળીએ વિષ્ણુ ભગવાનના એકસોને આઠ નામ ઓમ વિષ્ણુવે નમ કેશવાય નમ ॐ केशिशत्रवे नमः ॐ सनातनाय नमः ॐ कंसारये नमः ॐ धेनुकारये नमः ॐ शिशुपालरिपवे नमः ॐ प्रभुवे नमः यशोदानन्दनाय नमः ॐ शये नमः ॐ पुण्डरिनिभेक्षाणाय नमः ॐ दामोदराय नमः ॐ जगन्नाथाय नमः ॐ जगकर्त्रय नमः ॐ जगप्रियाय नमः ॐ नारायणाय नमः ॐ बलिध्वषिने नमः ॐ वामनाय नमः ॐ आदितिनन्दनाय नमः ॐ कृष्णाय नमः ॐ यदुकुलश्रेष्ठाय नमः ॐ वासुदेवाय नमः ॐ वशुप्रदाय नमः ॐ अनन्ताय नमः ॐ केटपारय नमः ॐ मल्लजिते नमः ॐ नरकान्तकाय नमः ॐ यच्छुत्ताय नमः ॐ श्रीधराय नमः ॐ श्रीमते नमः ॐ श्रीपतये नमः ॐ पुरुषोत्तमाय नमः ॐ गोविन्दाय नमः ॐ वनमालिने नमः ऋषिकेशाय नमः ॐ अखिलातिज्ञे नमः ऋषिहाय नमः ॐ दैत्यशत्रवे नमः ॐ मत्स्यदेवाय नमः ॐ जगमय्याय नमः ॐ भूमिधारिणे नमः ॐ महाकृमाय नमः ॐ वराहाय नमः ॐ पृथिवीपत्यै नमः ॐ वैकुठाय नमः ॐ पीतवाससे नमः ॐ चक्रपाणये नमः ॐ गदाधराय नमः ॐ शङ्खभृते नमः ॐ पद्मपाणये नमः ॐ नन्दकीने नमः ॐ गरुड्वजाय नमः ॐ चतुर्पूजाय नमः ॐ महाशत्वाय नमः ॐ महाबुद्धे नमः ॐ महाभुजाय नमः ॐ महातेजसे नमः ॐ महाबाहुप्रियाय नमः ॐ महोत्सवाय नमः ॐ प्रभवे नमः ॐ विश्वकशेनाय नमः ॐ शारदिने नमः पद्मनाभाय नमः ॐ जनार्दनाय नमः ॐ तुलसीवल्लभाय नमः ॐ अपराय नमः ॐ परेशाय नमः ॐ परमेश्वराय नमः ॐ परक्षेणहारिणे नमः ॐ परतृसुखदाय नमः ॐ परश्मे नमः ॐ हद्रैष्णाय नमः ॐ अम्बरस्थाय नमः ॐ अयाय नमः ॐ मोहदाय नमः ॐ मोहनाशनाय नमः ॐ समस्तपातध्वशिने नमः ॐ महाबलमत्तकाय नमः ॐ रमणाय नमः ॐ रुक्तिप्रतिज्ञाखण्डनाय नमः ॐ महते नमः ॐ दामभद्राय नमः ॐ कलेशहारिणे नमः ॐ गोवर्धनाय नमः ॐ हरये नमः ॐ पुतनारायणे नमः ॐ मुष्ठिकारय नमः ॐ यमलार्जुनभञ्जनाय नमः ॐ उपेन्द्राय नमः ॐ विश्वमूर्तये नमः ॐ व्योमपादाय नमः ॐ सनातनाय नमः ॐ परमात्मने नमः ॐ परब्रह्मणे नमः प्रणतार्तिविनाशनाय नमः ॐ त्रिविक्रमाय नमः ॐ महामायाय नमः ॐ योगविदे नमः ॐ विश्रवसे नमः ॐ निधये नमः ॐ श्रीनिवासाय नमः ॐ यज्ञभोक्ते नमः ॐ सुखप्रदाय नमः ॐ यज्ञेश्वराय नमः ॐ श्रीरावणारण्ये नमः ॐ प्रलबन्धनाय नमः ॐ श्री नमः ॐ अव्यायाय नमः इति विष्णु अष्टोत्तरशतनामावलिसम्पूर्णा બોલીએ શ્રી લક્ષ્મીપતિ ભગવાન નારાયણની જય મને આશા છે કે તમે આ વિડીયો જરૂર પસંદ આવ્યો હશે વિડીયો સંપૂર્ણ સાંભળવા બદલ ધન્યવાદ